मद्वयं मद्वयं चैव व्रत्रयं वचतुष्टयम् अनाकलिङ्गपुष्पाणि पुराणानि प्रचक्षते। अस्य श्लोकस्य कोऽपि अर्थः अस्ति वा? आम्, सर्वेषां पुराणानां नामासु आरम्भाक्षरः अत्र उक्तम्। तेषां ज्ञानेन सुलभतया पुराणानां नामानि स्मर्यन्ते। मां पुनः दर्शय। मद्वयं मार्कण्डेय मत्स्य, मद्वयं भागवत भविष्य, व्रत्रयं ब्रह्म ब्रह्माण्ड ब्रह्म वैवर्त्य, वचतुष्टयं वामन वायु वराह विष्णु, अग्नि वा नारद, पद्म लिलिंग, गरुड, कुकूर्म, स्कंद। ओहो, सम्यक्। 18 पुराणानि जातानि।